हरि ओम श्री गुरुभ्यो नमः श्री कृष्णाय नमः। सो टुडे वी विल स्टार्ट ऑफ विद द 11 विल फिनिश टू द 11 टू 20 श्लोकास ऑफ चैप्टर 7। ओके विल स्टार्ट विद ध्यान श्लोकास। नेक्स्ट स्लाइड। सो नारायणं सुरगुरुं जगदेकनाथं भक्तप्रियं सकललोकनमस्कृतं च त्रैगुण्यवर्जितमजं विभुमाद्यमीशम् वन्दे भवघ्नम् अमरासुरसिद्धवन्द्यम् नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरये। लेवेन्थ श्लोक। बलं बलवतां चाहम् बलं बलवता चाहम् कामरागविवर्जितम् कामरागविवर्जितम् धर्माविरुद्धो भूतेषु धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ। कामोऽस्मि भरतर्षभ। बलं बलवतां चाहं कामरागविवर्जितं धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ। बलं बलवतां चाहं कामरागविवर्जितं धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ। ये चैव सात्विका भावाः ये चैव सात्विका भावाः राजसास्तामसाश्च ये राजसास्तामसाश्च ये मत्त एवेति तान् विद्धि। मत्त एवेति तान् विद्धि न त्वहं तेषु ते मयि न त्वहं तेषु ते मयि। ये चैव सात्विका भावाः राजसास्तामसाश्च ये मत्त एवेति तान् विद्धि न त्वहं तेषु ते मयि। ये चैव सात्विका भावाः राजसास्तामसाश्च ये मत्त एवेति तान् विद्धि न त्वहं तेषु ते मयि। त्रिभिर्गुणमयैर्भावैः त्रिभिर्गुणमयैर्भावैः एभिः सर्वमिदं जगत् एभिः सर्वमिदं जगत् मोहितं नाभिजानाति। मोहितं नाभिजानाति
मामेभ्यः परमो व्ययम्। मामेभ्यः परमव्ययम्। त्रिभिर्गुणमयैर्भावैः एभिः सर्वमिदं जगत् मोहितं नाभिजानाति मामेभ्यः परमो व्ययम्। त्रिभिर्गुणमयैर्भावैः एभिः सर्वमिदं जगत् मोहितं नाभिजानाति मामेभ्यः परमव्ययम्। दैवी ह्येषा गुणमयी। दैवी हेषा गुणमयी। मम माया दुरत्यया। मम माया दुरत्यया। मामेव ये प्रपद्यन्ते। मामेव ये प्रपद्यन्ते। मायामेता तरन्ति ते। माया मे तां तरन्ति ते। दैवी ह्येषा गुणमयी। मम माया दुरत्यया। मामेव ये प्रपद्यन्ते। मायामेतां तरन्ति ते। दैवी हेषा गुणमयी। मम माया दुरत्यया। मामेव ये प्रपद्यन्ते। माया मे तां तरन्ति ते। न मां दुष्कृतिनो मूढ़ाः। न मां दुष्कृतिनो मूढ़ाः। प्रपद्यन्ते नराधमाः। प्रपद्यन्ते नराधमाः। मायया प्रहृतज्ञानाः। मायया पहृतज्ञानाः। आसुरं भावमाश्रिताः। आसुरं भावमाश्रिताः। न मां दुष्कृतिनो मूढाः। प्रपद्यन्ते नराधमाः। मायया प्रहृतज्ञानाः। आसुरं भावमाश्रिताः। न मां दुष्कृतिनो मूढाः। प्रपद्यन्ते नराधमाः। मायया पहृतज्ञानाः। आसुरं भावमाश्रिताः। चतुर्विधा भजन्ते माम्। चतुर्विधा भजन्ते माम्। जनाः सुकृतिनोऽर्जुन। जना सुकृतिनोऽर्जुन। आर्तो जिज्ञासुरर्थार्थी। आर्तो जिज्ञासुरर्थार्थी। ज्ञानी च भरतर्षभ। ज्ञानी च भरतर्षभ। चतुर्विधा भजन्ते मां। जनाः सुकृतिनोऽर्जुन। आर्तो जिज्ञासुरर्थार्थी। ज्ञानी च भरतर्षभ।
चतुर्विधा भजन्ते माम् जना सुकृतिनोऽर्जुन आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ। तेषां ज्ञानी नित्ययुक्तः तेषां ज्ञानी नित्ययुक्तः एकभक्तिर्विशिष्यते एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनोऽत्यर्थम् प्रियो हि ज्ञानिनोऽत्यर्थम् अहं स च मम प्रियः अहं स च मम प्रियः तेषां ज्ञानी नित्ययुक्तः एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनोऽत्यर्थम् अहं स च मम प्रियः तेषां ज्ञानी नित्ययुक्तः एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनोऽत्यर्थम् अहं स च मम प्रियः उदाराः सर्वे वैते उदाराः सर्वे वैते ज्ञानी त्वात्मैव मे मतम् ज्ञानी त्वात्मैव मे मतम् आस्थितः स हि युक्तात्मा आस्थितः स हि युक्तात्मा मामेवानुत्तमां गतिम् मामेवानुत्तमां गतिम् उदाराः सर्व एवैते ज्ञानी त्वात्मैव मे मतम् आस्थितः स हि युक्तात्मा मामेवानुत्तमां तमाम गतिम् उदाराः सर्वे वैते ज्ञानी त्वात्मैव मे मतम् आस्थितः स हि युक्तात्मा मामेवानुत्तमां गतिम् बहूनां जन्मनाम् अन्ते बहूनां जन्मनाम् अन्ते ज्ञानवान् मां प्रपद्यते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति वासुदेवः सर्वमिति स महात्मा सुदुर्लभः स महात्मा सुदुर्लभः बहूनां जन्मनाम् अन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति स महात्मा सुदुर्लभः बहूनां जन्मनाम् अन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति स महात्मा सुदुर्लभः कामैस्तैस्तैहृतज्ञानाः कामैस्तैस्तैर्हृतज्ञानाः
प्रपद्यन्तेऽन्यदेवताः प्रपद्यन्तेऽन्यदेवताः तं नियममास्थाय तं नियममास्थाय प्रकृत्या नियता स्वया प्रकृत्या नियता स्वया कामैस्तैस्तैहृतज्ञानाः प्रपद्यन्तेऽन्यदेवताः तं नियममास्थाय प्रकृत्या नियता स्वया कामैस्तैस्तैहृतज्ञानाः प्रपद्यन्तेऽन्यदेवताः तं नियममास्थाय प्रकृत्या नियता स्वया। Thank you, Vinaji. Okay, let's go to the last to last week's first 10 shlokas of chapter 7. Sampadaji, over to you. Om Shri Paramatmane Namaha Ne Namaha Atha Sapto Modhyayaha Jnana Vijnana Yogaha Shri Bhagavan Uvacha Maya Saktamana Partha Yogam Yunam Jamadashrayaha Asamshayam Samak यथाज्ञास्यसि तृष्टतृणु ज्ञानं तेहं सविज्ञानमिदं रुक्षाम्यशेतः शेषतः यज्ञात्वा नेह भूयोऽन्यत् ज्ञातव्यम् अस्मि ज्ञातव्यमवशिष्यते मनुष्याणां सहस्रेषु कच्चिद्यतिसिद्धये यततामपि सिद्धानां कश्चिन्मां वेति तत्त्वतः भूमिरापो नलो वायु खं मनो बुद्धिरेव च अहंकार इतीयं मे भिन्ना प्रकृतिरष्टथा अपरेयमित तत्सत्त्वज्ञां कृतिं विद्धि मे परां जीवबुद्धां महाबाहो ययेदं धार्यते जगत् एतद्योनिनिभूतानि सर्वाणीत्युपधारय अहं कृत्सन् कृत्सज्ञस्य जगतः प्रभा प्रभवा फल प्रलयस्तथा मत्थ परतरं नान्यत् किञ्चित्तस्ति धनञ्जय मयि सर्वमिदं प्रोतम् सूत्रे मणिगणा इव रसोऽहं प्यस्यु कौन्तेय प्रभास्मि शशिसूर्ययोः प्रणवः सर्ववेदेषु शब्दहे पौरुषं ऋषु पुण्यो गन्ध पृथिव्यां च
तेजश्चास्मि विभावसौ जीवन्नं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजं मां सर्वभूतानां विद्धि पार्थसनातनं बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहम्। श्रीकृष्णार्पणमस्तु। Thank you, Sampada ji. So we'll go back to today's shlokas. So maybe we'll do in one order, then we can just, people can repeat. So yeah, that one. Okay. So who wants to start? So then we can go in the same cycle again. Ajit ji? Yeah, I'll start. Balam balavatam chaham amaraga vivarjitam Dharma viruddho bhuteshu kamosmi bharatarshabha. Sheila ji, I can see you on the... Yeah, please. Okay. ये चैव सात्विका भावाः राजसास्तामसाश्च ये मत्थ एवेति तान् विद्धि न त्वहं तेषु ते मयि। त्रिभिर्गुणमयैर्भावैः येभिः सर्वमिदं जगत् मोहितं नाभिजानाति मामेभ्यपरमव्ययम्। दैवीहेषा गुणमयी मम मया दुरत्यायया मामेव ये प्रपद त्यन्ते मयामेतां दहन्ति ते। मयामेता ओके। संपदा जी न मां दुष्कृति नो मुदाः प्रपद्यन्ते नरधमाः मायया पर्युत ज्ञानः आसुरं भावमाश्रिताः। चतुर्विधा भजन्ते मां जनाः सुकृतिनोऽर्जुन अर्थो जिज्ञासुरार्थार्थी ज्ञानी च भरतर्षभ। Back to Ajit ji. It hasn't moved the slide. Next slide. So, next slide, please. Yeah. Oh, yeah, sorry. Tesham, yeah, carry tesham on. Tesham yuktaha. Sorry. Tesham jnani nitya yuktaha. Eka bhaktir vishishyate. प्रियो हि ज्ञानिनोत्यर्थम् अहम् स च मम प्रियः। उदाराः सर्व एवैते ज्ञानीतात्मैव मे मतम् आस्तितः स हि युक्तात्मा मामेवानुत्तमां गतिम्। बहूनां जन्मनामन्ते ज्ञानी ज्ञानवाम् प्रपद्यते वासुदेवः सर्वमिति समहात्मा सुदुर्लभः। लास्ट वन
कामैस्तैस्तैर्कृतज्ञानः प्रपद्यन्तेऽन्यदेवताः तं तं नियममास्थाय प्रकृत्या नित्या स्वया नियता स्वया। Any doubts in this or the previous ones? We have 2 minutes. So if we go back to the first 10 shlokas, the first shloka, I think here, Sataji, it's yogam yunjan madashrayah. Yogam yunjan madashrayah. Yeah. And six, and yajnyatva. And sixth one, next chapter, next line. Aham krutsnasya jagatah. Neetaji, for the 11th verse, if you go to the 11th verse, please. So you have here balam balavatam chaham, and the one that I have here from Prabhanjanacharya is balam balavatam asmi. So there's slight difference in two different texts. Balam balavatam chaham, and I have as balam balavatam asmi kama rag vivarjitam. Sure. Oh, that's interesting. Yeah. Yes, this one we have never. Yeah, the meaning balavatam chaham. I just check in Padmanabhacharya as well. We have two texts here, both of them say chaham. Chaham, okay. So Prabhanjan says balavatam asmi. Okay. This is Bandhanji, this one which says chaham. Chaham, right. Thanks, Suresh. Okay. Any other doubts? Any pronunciation ones you want to repeat? It is the same meaning, isn't it? Balavatam cha aham, but balavatam asmi. The meaning is same. So yeah, meaning is same. I think 10th chapter also has a lot of asmi rather than here. It is 7th. Well, the vibhutis are different. So correct. Yeah, that's right. Yeah. Okay. So, if there are no further doubts, or... Sorry, Neetaji, could I just do the 13th one? Yes, please do. Yeah. Tripir gunamayair bhavaihi ebhi sarvamitam jagat mohitam nabhi janati mamebhyah paramavyayam. Perfect. So that's... Yeah, Tribhir guna mayai avaihi. Correct. Perfect. Yeah. Okay. So if there are no further doubts, then we will close this session and join the Upanishad Chintana. Sri Krishna Arpanamas. Hare Krishna.